शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृद्विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शिशुहितां कुर्वे तर्कसङ्ग्रहदीपिकाम्। तत्र गन्धवती पृथिवी साद्विविधा नित्या नित्या च नित्या परमाणुरूपा अनित्या कार्यरूपा। तत्र उद्देशक्रमानुसारेण प्रथमं पृथिव्याः लक्षणमाह। नाम द्रव्याणां यदुद्देशवाक्यमासीत्, उद्देशं नाम किम्? उद्देशः नाम नाम्ना पदार्थसङ्कीर्तनम् उद्देशः इति उच्यते। तर्हि अस्माकं तत्र न्यायभाष्ये अयमेकः विशिष्टः क्रमः, नाम विशिष्टा पद्धतिरस्ति, यया पद्धत्या न्यायदर्शनं नाम न्यायसूत्राणि लिखितानि। उद्देशः लक्षणं परीक्षा इति उच्यते तस्य क्रमस्य। आदौ उद्देशः, तदुत्तरं लक्षणं, तदुत्तरं परीक्षा इति। तथा च तत्रापि न्यायसूत्रेष्वपि उद्देशग्रन्थः, लक्षणग्रन्थः, परीक्षाग्रन्थः इति विभागः भवति। तर्हि उद्देशः नाम किं? नाम्ना पदार्थसङ्कीर्तनम् उद्देशः। नाम आदौ किं कृतम्? अत्रापि सप्तपदार्थानाम् उद्देशवाक्यानि रचितानि। उद्देशः एवं तदुत्तरं विभागश्च। नाम उद्देशवाक्यं तु भवति सप्तपदार्थाः इति वाक्यं, प्रथमं वाक्यं। तदुत्तरम् अभावश्चतुर्विधः इत्येतत् पर्यन्तं यद् वाक्यमस्ति तत् तानि वाक्यानि विभागवाक्यानि भवन्ति। अयं सर्वोऽपि ग्रन्थः उद्देशग्रन्थः इति वक्तुं शक्यते। तत्र किं द्रव्यगुणकर्मसामान्यविषयसमवायाभावः सप्तपदार्थाः इत्यारभ्य अभावश्चतुर्विधः प्रागभावः प्रध्वंसाभावो अन्योन्याभावश्चेति इति पर्यन्तम् अयं यः ग्रन्थः सः उद्देशग्रन्थः इति वक्तुं शक्यते। तर्हि उद्देशः इत्यनेन किं क्रियते? परिचयः। नाम्ना पदार्थसङ्कीर्तनम्। नामानि दत्तानि, सप्तपदार्थाः, तेषां नामानि कानि, नवद्रव्याणि, तेषां नामानि कानि इति नाम्ना पदार्थानां नाम प्रतिपाद्यविषयाणां परिचयः क्रियते। तदुत्तरं किं क्रियते? तदुत्तरं लक्षणमुच्यते। उद्देशः लक्षणं। लक्षणं नाम किम्? इदानीं यत् तत्र गन्धवती पृथिवी, तस्य असाधारणधर्मेण धर्मपुरस्कारेण धर्मिणः तत्र ज्ञानं भवति लक्षणेन। तर्हि तदुत्तरं लक्षणग्रन्थः। अत्र अधिकतया परीक्षाग्रन्थः अस्माकम् अत्र नास्ति, यतः अयं प्रकरणग्रन्थः इति कृत्वा अत्र परीक्षा बहु न भवति। अन्यत्र यदि न्यायभाष्ये पश्यामश्चेत् तत्र परीक्षा अपि भवति। नाम सुखदुःखादि साधनमिन्द्रियं मनः इत्यादिकं यदुक्तं, किमर्थं तत्? अत्रापि किञ्चित् परीक्षा, यथा अस्माभिः लक्षणस्य दलसार्थक्यं यदुच्यते तदपि परीक्षारूपमेव भवति इत्यपि वक्तुं शक्यते। तर्हि एवं रूपेण अत्र भवति। तर्हि इतः परं किं क्रियते? लक्षणमुच्यते। तत्र गन्धवती पृथिवी। तर्हि तत्र उद्देशक्रमानुसारेण प्रथममस्ति पृथिवी। अतः पृथिव्याः प्राथम्यात्, किमर्थं क्रमे प्रथमतया पृथिवी निर्दिष्टे इति कृत्वा पृथिव्याः लक्षणमुच्यते गन्धवती पृथिवी। तर्हि उच्यते उद्देशः नाम कः? नाम्ना पदार्थसङ्कीर्तनम् उद्देशः। उद्देशक्रमे च सर्वत्र इच्छैव नियामकः। तर्हि तत्र पृथिव्यप्तेजो वायुवाकाशकालदिगात्मनांसि इत्येव किमर्थं वक्तव्यं? मनः पृथिवी इत्यादिरीत्या किमर्थं न वक्तव्यम् इति चेत् केवलं तत्र इच्छा एव तत्र नियामिका भवति। अत्र किमर्थमेवम् उक्तम् इत्युक्तौ अन्यत्र पृथिवीमारभ्यैव अस्ति। मूले सूत्रग्रन्थेषु पृथिवीमारभ्यैव अस्ति इत्यतः प्रकृतेपि पृथिव्याः एव स्वीकृतं। तर्हि गन्धवत्वं पृथिव्याः लक्षणम् इदमागतं। तर्हि यथा वा पूर्वं गुणवत्वं द्रव्यस्य लक्षणम् इत्युक्तं तद्वत् प्रकृते गन्धवत्वम् आगतं। तर्हि ननु सुरभ्यवयवारब्धे द्रव्ये परस्परविरोधेन गन्धानुत्पादादव्याप्तिः। घटं प्रति असमवायिकारणं किं? कपालद्वयसंयोगः। समवायिकारणं कपालः। तर्हि कपालद्वयं घटस्य उत्पत्तौ अपेक्षते इति अभिप्रायः। तर्हि कपालद्वयं नाम साधारणतया कथमस्ति? किं समवायिकारणे विद्यमानः गुणः कार्ये गुणं प्रति कारणं भवति।
श्वेतपटः श्वेतवर्णे किमर्थमस्ति इत्युक्तौ श्वेतपटस्य यत् समवायिकारणं तन्तुः सः अपि श्वेतवर्णे अस्ति। तर्हि तन्तुषु विद्यमानश्वेतरूपं पटे श्वेतरूपं प्रति कारणं भवति, असमवायिकारणं भवति इति भवति। तर्हि इदं तत्र आगतं न्यायबोधन्यां द्वितीय असमवायिकारणलक्षणे आगतमस्ति। तर्हि घट कपालगतगन्धः एव घटे गन्धमपि उत्पादयति इति वक्तव्यं। तर्हि घटे कपाले यादृशः गन्धः तादृश एव गन्धः घटेपि भवति। तर्हि इदानीं गन्धः तावत् द्विविधः, सुरभिगन्धः असुरभिगन्धश्चेति। यदि कपालद्वयेपि सुरभिगन्धः अस्ति चेत् घटेपि सुरभिगन्धः भवति अथवा असुरभिगन्धो वा इति सम्यक्। किन्तु एकस्मिन् कपाले सुरभिगन्धः अपरस्मिन् कपाले असुरभिगन्धः अस्ति। यत्र सुरभिगन्धः भवति तत्र असुरभिगन्धो न भवति, यत्र असुरभिगन्धः तत्र सुरभिगन्धो न भवति, परस्परं विरोधः अस्ति। तर्हि एकत्रैव द्विविधः अपि गन्धः अस्माभिस्तु नानुभूयते। तर्हि यत्र घटः सुरभि असुरभि अवयव आरब्धः अस्ति, नाम सुरभि कपाल असुरभि कपाल द्वाभ्याम् अथवा द्वयेन वा उत्पन्नः अस्ति, तत्र परस्परं विरोधात् कपालगत एकत्र प्रथमकपालगत सुरभिगन्धः द्वितीयकपालगत असुरभिगन्धः परस्परं प्रतिबन्धकं भवति इत्यतः कार्ये घटे न किमपि गन्धं न उत्पादयति। तर्हि तादृशः यः घटः अस्ति तत्र घटे गन्धः नास्ति। तदेव उच्यते परस्परविरोधेन, तत्र सुरभि असुरभि गन्धयोः परस्परं विरोधात् कार्ये न किञ्चित् गन्धः उत्पद्यते। तर्हि गन्धानुत्पादादव्याप्तिः गन्धवत्वरूप लक्षणम् अव्याप्तम्। तर्हि तत्र आशंका पुनः भवेत्, गन्धप्रतीतिस्तु अस्ति वा न वा घटे? नाम सुरभि असुरभि कपालद्वयारब्धेऽपि घटे गन्धप्रतीतिस्तु अस्ति। तर्हि स च गन्धप्रतीतिः कथम् उपपाद्यते? यदि घटे गन्धः न स्यात् तर्हि तादृश घटे गन्धः नोपलभ्येत, नाम किं निर्गन्धः घटः इति कदाचित् भवति वा न भवति। गन्धस्य तु प्रतीतिर्नाम किम् अनुभवः तु अस्ति एव। तर्हि तादृश अनुभवः नैव उपपादयितुं शक्येत यदि सुरभि असुरभि कपालद्वय आरब्धे घटे गन्धः नाङ्गीक्रियते चेत् तत्र गन्धस्य प्रतीतिरेव न स्यात्, गन्धस्य अनुभवः एव न स्यात्, किन्तु प्रतीतिस्तु अस्ति। अतः तत्कथम् उपपाद्यताम्? अतः प्रतीत्यन्यथानुपपत्या तत्र गन्धः अङ्गीकर्तव्यमित्युक्तौ तथा क्लेशः नास्ति, अवयवगन्धस्य एव तत्र भानसम्भवेन। नाम तत्र मार्गः मध्ये कश्चन मार्गः भवितुमर्हति, यथा चित्ररूपमित्यस्ति। चित्ररूपं कुत्र भवति? यत्र पटस्य आरम्भकतन्तवः नानारूपेषु विद्यन्ते तत्र पटे एकं रूपं न भवितुमर्हति, अतः चित्ररूपमित्यतिरिक्तरूपम् अङ्गीकृतम्। तद्वत् प्रकृते चित्रगन्धः अप्यङ्गीकर्तव्यो वा इत्युक्तौ तथा नापेक्षते। चित्रगन्धस्य अङ्गीकारापेक्षा नास्ति। किमर्थं नास्ति इत्युक्तौ पटे चित्ररूपं नाङ्गीक्रियते चेत् कश्चन क्लेशः अस्ति। किमिति क्लेशः? चित्रपटस्य प्रत्यक्षं न स्यात्। किमर्थं? चक्षुषा यद् द्रव्यं गृह्यते तस्मिन् द्रव्ये समवायसम्बन्धेन रूपं नास्ति चेत् तादृशद्रव्यस्य किं चक्षुरिन्द्रियेण प्रत्यक्षमेव न स्यात्। वायौ रूपं नास्ति तथा एव खलु वायोः चक्षुर्वेद्यत्वं नास्ति। अतः चित्ररूपं यदि नाङ्गीक्रियते पटे तर्हि तत्र पटे समवायसम्बन्धेन रूपस्य अभावात्। किमर्थम् इति चेत् द्रव्यचाक्षुषे यथा वा चक्षुस्संयोगः कारणम् आलोकसंयोगः कारणं तद्वद् रूपमपि कारणं समवायसम्बन्धेन। यद्द्रव्यं प्रत्यक्षं भवति, यस्य द्रव्यस्य प्रत्यक्षं भवति तस्मिन् द्रव्ये समवायसम्बन्धेन रूपं भवेत्। तर्हि यदि रूपं न स्यात् तर्हि चित्रपटस्य प्रत्यक्षत्वं न स्यात्, चक्षुरिन्द्रियेण ग्राह्यत्वं न स्यात् इति कश्चन क्लेशः भवेत्। किन्तु गन्धस्थले तथा नास्ति। किमर्थं? कानि इन्द्रियाणि द्रव्यग्राहकाणि? महोदय, चक्षुरिन्द्रिय एवं च त्वगिन्द्रिय। तावदेव?
आम्। तत्र एका पङ्क्तिरस्ति न्यायबोधिन्यां चक्षुस्त्वं मनांसि त्रीण्येव द्रव्यग्राहकाणि अन्यानि गुणग्राहकाणि। मनः हम्म। मनः मनः अपि आत्मा, मनसा आत्मा गृह्यते खलु। एवं। तर्हि घ्राणेन्द्रियं द्रव्यग्राहकं नास्ति। अतः समवायसम्बन्धेन घटे चित्रगन्धः यदि न स्यात् तर्हि घटस्य किं घ्राणप्रत्यक्षविषयत्वं न स्यात् इति चेत् इष्टापत्तिः। यतः घ्राणेन्द्रियेण घटस्य प्रत्यक्षं न भवति, गन्धस्य एव प्रत्यक्षं भवति। यतः द्रव्यग्राहकत्वं नास्ति तस्य, घ्राणेन्द्रियस्य द्रव्यग्राहकत्वं नास्ति। तर्हि तर्हि किं जातम् इदानीं? चित्रगन्धः यदि नास्ति, अवयवगतगन्धः नाम प्रथमकपालगत सुरभिगन्धो वा द्वितीयकपालगत असुरभिगन्धो वा तस्य तस्य ग्रहणमेव भवति तादृशघटे, न तु घटे कश्चन अतिरिक्तः गन्धः अस्ति इत्यङ्गीक्रियते चेत् न कश्चन क्लेशः। अतः चित्रगन्धस्तु न अङ्गीक्रियते, अवयवगतगन्धस्यैव भानं सम्भवति इत्यतः गन्धप्रतीतिर्न भवति इति वक्तुं न शक्यते। गन्धप्रतीतिस्तु भवति, किन्तु कुत्र गतगन्धः भवति, प्रतीतिः कस्य गन्धस्य प्रतीतिर्भवति इत्युक्तौ न तु घटगतगन्धस्य प्रतीतिः अपि तु कपालगतगन्धः तत्र प्रतीयते इत्यङ्गीकर्तुं शक्यते। तर्हि अन्ततो गत्वा किमागतं? गन्धवत्वरूपलक्षणं सुरभ्यसुरभ्यवयवारब्धे घटे नास्ति इत्यव्याप्तिरस्ति एव खलु इति एकः दोषः। द्वितीयः उत्पन्नविनष्टघटादावव्याप्तिः। उत्पन्नविनष्टघटः नाम पूर्वमागतं, वक्तुं शक्नुवन्ति वा उत्पन्नविनष्टघटः नाम कथमिति क्षणप्रक्रिया? आम्। प्रथमे कपाले प्रथमक्षणे क्रिया भवति, द्वितीये क्षणे प्रथमे कपाले क्रियातः विभागः, तृतीये क्षणे प्रथमे कपाले विभागात् पूर्वदेशसंयोगनाशः, एवं च द्वितीये कपाले चतुर्थे क्षणे प्रथमे कपाले उत्तरदेशसंयोगः, एवं च द्वितीये कपाले विभागः, पंचमे क्षणे प्रथमे कपाले घटोत्पत्तिः, द्वितीये कपाले पूर्वदेशसंयोगनाशः। प्रथमे कपाले घटोत्पत्तिरिति न वक्तव्यं, घटोत्पत्तिः द्वितीये कपाले पूर्वदेशसंयोगनाशः, षष्ठे क्षणे द्वितीये कपाले उत्तरदेशसंयोगः, तदेव घटनाशः। तर्हि तादृशस्थले एकमेव क्षणं घटः तिष्ठति इत्यतः उत्पन्नं द्रव्यं क्षणम् अगुणम् अक्रियञ्च तिष्ठति इति न्यायेन तत्र गन्धस्य उत्पत्तिर्न सम्भवति इत्यतः गन्धवत्वरूपलक्षणस्य तत्र उत्पन्नविनष्टघटे अव्याप्तिः अस्ति इति चेत् इत्यतः अव्याप्तिरस्ति गन्धवत्वरूपलक्षणस्य इति चेत् उच्यते गन्धसमानाधिकरणद्रव्यत्व अपरजातिमत्वस्य विवक्षितत्वात्। गन्धसमानाधिकरणा या द्रव्यत्व अपराजातिः नाम द्रव्यत्व न्यूनवृत्तिजातिः इत्युच्यते। द्रव्यत्व अपरत्वम्, अपरत्वं नाम न्यूनवृत्तित्वम्। अत्र कश्चन नूतनः विषयः अस्ति। न्यूनवृत्तित्वं नाम किम् इति चेत् तदधिकरणवृत्ति अत्यन्ताभावप्रतियोगित्वम्। किं? तदधिकरणवृत्ति अत्यन्ताभावप्रतियोगित्वम्। द्रव्यत्वन्यूनवृत्तित्वं नाम द्रव्यत्व अपरजातिमत्वं, द्रव्यत्व अपरत्वं नाम द्रव्यत्वन्यूनवृत्तित्वं जातौ। तर्हि द्रव्यत्वन्यूनवृत्तित्वं नाम द्रव्यत्वसमानाधिकरण अत्यन्ताभावप्रतियोगित्वं। तादृश अत्यन्ताभावप्रतियोगी जातिः का भवति? द्रव्यत्वं भवति वा? द्रव्यत्वसमानाधिकरण अत्यन्ताभावप्रतियोगित्वं द्रव्यत्वे अस्ति वा? नास्ति। तर्हि कुत्र अस्ति? पृथिवीत्वे अस्ति वा?
नावगतं महोदय। पृथिवीत्वे द्रव्यत्वं न्यूनवृत्तित्वम् अस्ति वा? द्रव्यत्वं न्यूनवृत्तित्वं नाम किं? द्रव्यत्वसमानाधिकरण अत्यन्ताभाव प्रतियोगित्वं। तर्हि द्रव्यत्वाधिकरणं जलं किं? द्रव्यत्वाधिकरणं जलं। जले पृथिवीत्वमस्ति वा? नास्ति। तर्हि द्रव्यत्वसमानाधिकरणः अत्यन्ताभावः, पृथ्वीत्वं नास्ति इत्यत्यन्ताभावः, तत्प्रतियोगित्वं पृथिवीत्वे। एवमेव द्रव्यत्वाधिकरणं पृथिवी, तत्र जलत्वं नास्ति। तर्हि द्रव्यत्वसमानाधिकरण अत्यन्ताभावः, जलत्वं नास्ति इत्यत्यन्ताभावः, तत्प्रतियोगित्वं जले जलत्वे। इत्येवं रूपेण पृथिवीत्व जलत्व वायुत्व आकाशत्व कालत्व दिक्त्व मनस्त्व आदि याः नवजातयः सन्ति, तासां जातीनां किमस्ति? द्रव्यत्वं न्यूनवृत्तित्वम् अस्ति। तदेव प्रकृते द्रव्यत्व अपरत्वं नाम। अवगतम्? इदं पुनः पुनः उच्यते। यदा न्यूनवृत्तित्वम् इति आगच्छति तत्र स्मर्तव्यमिदम्। अतः नवस्वपि जातिषु द्रव्यत्वं न्यूनवृत्तित्वं साधनीयम्। एवमेव गुणत्वं न्यूनवृत्तित्वं 24 जातिषु। सः एकः अभ्यासः आदौ एव साधनीयः। तदानीमेव इदं मनसि गच्छति, अन्यथा क्लेशः भवति पुनः। व्याप्यत्वं भिन्नं, न्यूनवृत्तित्वं भिन्नं। व्याप्यत्वं तदभाववदवृत्तित्वं। न्यूनवृत्तित्वं तदधिकरणवृत्त्यत्यन्ताभाव प्रतियोगित्वम्। अनयोः मध्ये भेदः सम्पादनीयः। तर्हि इदानीं किमस्ति? गन्धसमानाधिकरणा या द्रव्यत्व न्यूनवृत्ते द्रव्यत्व अपराजातिः इत्युक्तौ का? पृथिवीत्वजातिः। तादृजातिमत्वस्य पृथिवीभ्यां सत्त्वात् लक्षणसमन्वयः भवति। इदानीम् अत्र द्रव्यत्व अपरजातिमत्वम् इत्येतावदेव वक्तुं शक्यते खलु? तथा चेत् कः क्लेशः? द्रव्यत्व अपरजातिमत्वम् एव पृथिव्याः लक्षणम् इत्युच्यते चेत् कः क्लेशः? तर्हि जलत्वं तेजस्त्वं जलत्वं स्वीकृत्य जलादौ अतिव्याप्तिः। अतः किं स्वीकृतं? गन्धसामानाधिकरण्यं कुत्र निवेशितं? द्रव्यत्व अपरजातौ। इदमपि मनसि स्थापयन्तु। गन्धसामानाधिकरण्यं कुत्र? द्रव्यत्वे वा द्रव्यत्व अपरजातौ वा? द्रव्यत्वापरजातौ। द्रव्यत्वापरजातौ। तर्हि गन्धः यत्र अस्ति तत्र पृथिवीत्वम् अस्ति इत्यभिप्रायः। द्रव्यत्व अपरत्वं यदि न निवेश्यते तर्हि किं भवति? गन्धसमानाधिकरणजातिमत्वम्। तर्हि गन्धसमानाधिकरणजातिमत्वम् इति लक्षणं क्रियते चेत् कः क्लेशः? द्रव्यत्वं भवति वा? गन्धसमानाधिकरणा जातिः। द्रव्यत्वं स्वीकुर्मश्चेत् द्रव्यत्वं स्वीकुर्मश्चेत् कुत्र अतिव्याप्तिः? पृथिव्याः लक्षणमिदं जलादौ अतिव्याप्तिः इति वक्तव्यम्। कस्य लक्षणम् उच्यते? गन्धसमानाधिकरणजातिमत्वमित्युक्तौ गन्धसमानाधिकरणा जातिः द्रव्यत्वजातिरपि। द्रव्यत्वजातिमत्वमादाय जलादौ अतिव्याप्तिः। यदि सत्ताजाति स्वीक्रियते चेत् सत्ता कुत्र अस्ति? द्रव्यगुणकर्मसु। तर्हि गन्धसमानाधिकरण सत्तारूपजातिमत्वं कुत्र? द्रव्यगुणकर्मसु त्रिष्वप्यस्ति इति कृत्वा जलादि द्रव्यगुणकर्मसु अतिव्याप्तिः। अवगतम्? अतः द्रव्यत्व अपरत्वम् इति जातौ विशेषणं दत्तं। तदेव उच्यते। ननु जलादावपि
इदं जातं तर्हि इदं केवलं अत्र सार्थक्यं चिन्तनीयम् इदं तदुत्तरम् इदमत्र ग्रन्थे नास्ति तथापि चिन्तनं कर्तव्यम् अनन्तरं किमस्ति ननु जलादावपि गन्धप्रतीतेरतिव्याप्तिरिति चेत् जले गन्धः अनुभूयते वा न वा आम् अनुभूयते पर्फ्यूम् सर्वं जले एव भवति खलु लिक्विड् तर्हि अनुभूयते वा न वा इति चेत् अतः तत्रातिव्याप्तिः गन्धवत्वलक्षणस्य इति चेन्न अन्वयव्यतिरेकाभ्यां पृथ्वीगन्धस्यैव तत्र भानाङ्गीकारात् तर्हि यदा कदापि जले गन्धः सुरभिगन्धो वा असुरभिगन्धो वा भवति चेत् सः गन्धः कस्य भवति इत्युक्तौ तत्र विद्यमान पार्थिवभागस्यैव यदि किमपि किं पर्फ्यूम् किमपि कर्तव्यं चेत् किं क्रियते पुष्पाणां तत्र क्वाथः क्रियते ततः यत् स्टीम् आगच्छति तदेव भवति पर्फ्यूम् तर्हि तत्र किमस्ति पुष्पैर्विना तत्र इदं तद् नैव जायते तद्भवति तत्र गन्धः नैव उपलभ्यते अतः तत्र पृथिवीसंयोगः अस्ति अन्वयव्यतिरेकाभ्यां यदि पार्थिवद्रव्यसंयोगः अस्ति चेत् जले गन्धः अनुभूयते यदि नास्ति तर्हि नानुभूयते इत्यन्वयव्यतिरेकाभ्यां पृथिवीगन्धस्यैव तत्र भानाङ्गीकारात् जातम् इदानीं गन्धवत्वं वा अथवा गन्धसमानाधिकरण द्रव्यत्वव्यापरजातिमत्वं वा भवतु इदं न केवलम् अस्यैव लक्षणस्य सर्वेषां लक्षणानां काले अतिव्याप्तिरिति शङ्का किमर्थं कालः सर्वाधारः सर्वस्यापि आधारः भवति कालः तर्हि कालिकसम्बन्धेन सर्वाणि लक्षणानि काले विद्यन्ते गन्धवत्वं वा भवतु यदन्यत् किञ्चित् वा भवतु तर्हि सर्वेषां लक्षणानां काले अतिव्याप्तिः इत्याशङ्का ननु तथापि कालस्य सर्वाधारतया सर्वेषां लक्षणानां तत्रातिव्याप्तिरिति चेन्न सर्वाधारता प्रयोजक संबंध भिन्न संबंधेन लक्षणस्याभिमतत्वात् लक्षणतावच्छेदकः कश्चन संबन्धः भवति गन्धवत्वं यद्युच्यते तर्हि केन संबन्धेन गन्धवत्वम् अत एव गन्धत्वावच्छिन्न समवायसम्बन्धावच्छिन्नादेयता निरूपिताधिकरणतावत्वम् इत्यादिकं तत्रोक्तम् समवायसम्बन्धावच्छिन्नत्वं किमर्थं कालिकसम्बन्धमादाय दोषः स्यादिति कृत्वैव समवायसम्बन्धावच्छिन्नत्वं निवेश्यते तर्हि तत्र सर्वेषामेव लक्षणानां कालिकसम्बन्धेन काले विद्यमानत्वात् काले अतिव्याप्तिः स्यादिति चेत् अत्र किमुच्यते लक्षणं केन सम्बन्धेन अभिमतं सर्वाधारता प्रयोजक संबंध भिन्न संबंधेन सर्वाधारता प्रयोजक संबंधः कालिक संबंधः तदतिरिक्त संबंधेन इत्युक्तत्वात् नातिव्याप्तिः इति पृथिवीं विभजते साद्विविधेति नित्यत्वं नित्या च नित्यत्वं नाम किं ध्वंसा प्रतियोगित्वं ध्वंस प्रतियोगित्वम् अनित्यत्वम् इदं सर्वं मनसि धर्तव्यं नित्यत्वं नाम किं ध्वंसा प्रतियोगित्वम् अनित्यत्वं नाम किं ध्वंस प्रतियोगित्वम् इदं सर्वं पुनस्त्रिविधा शरीरेन्द्रिय विषय भेदात् शरीरमस्मदादीनाम् इन्द्रियं गन्धग्राहकं घ्राणं नासाग्रवर्ती विषयो मत्पाषाणादि प्रकारान्तरेण पुनर्विभजते प्रकारान्तरेण विभजते नित्यपृथिव्याः वा अनित्यपृथिव्याः वा अयं विभागो न पुनः सर्वस्याः एव पृथिव्याः त्रेधा विभागः इत्यभिप्रायः पुनरिति आत्मनः भोगाय शरीरं नाम किम् आत्मनो भोगायतनं किम् आत्मनः भोग आयतनं भोगः नाम किं सुख दुःख साक्षात्कारः तदेव उच्यते यदवच्छिन्नात्मनि भोगो जायते तद् भोगायतनं तदेव शरीरम् आत्मा किमस्ति विभुपदार्थो वा न वा नैयायिकानां मते विभुः चेत् सर्वत्र विद्यते सर्वत्र विद्यते चेत् तर्हि कुत्र अस्माकं सुख दुःख साक्षात्कारो भवति शरीरं यत्र भवति तत्रैव इति कृत्वा यदवच्छेदेन आत्मनि अथवा यदवच्छिन्नात्मनि भोगः जायते तद् भोगायतनं भोगः नाम किं सुखदुःखान्यतर साक्षात्कारो भोगः सुखस्य वा दुःखस्य वा यः अनुभवः सः भोगः कुत्र भवति अस्माकं शरीरे एव भवति यदि शरीरं नास्ति चेत् भोगः न सम्भवति अतः इदम् उच्यते भोगायतनम् इति तर्हि अत्र आगच्छति जातं शरीरं नाम किम् इति जातं शरीर इन्द्रिय विषय भेदात् इत्युक्तम्
इदानीम् इन्द्रियं नाम किं शब्देतरोद्भूतविशेषगुण अनाश्रयत्वे सति ज्ञानकारणमनस्संयोगाश्रयत्वम् शब्देतर उद्भूत विशेषगुण अनाश्रयत्वे सति ज्ञानकारणमनस्संयोगाश्रयत्वम् इदम् अत्यन्तं मुख्यं लक्षणं नाम ये विशेषगुणाः के न स्मर्यते रूपलक्षणे वा कुत्रचित् आगतं न्यायबोधने आगतं खलु आम् आगतम् पूर्णं न स्मर्यते तत्र शब्दो वैशेषिकः रसस्पर्शः स्नेहः सांसिद्धिको द्रवः बुद्ध्यादिभावनान्ताश्च शब्दो वैशेषिका गुणाः भवतु तर्हि एतावत्पर्यन्तं चिन्तनं कुर्वन्तु अग्रे तदपि एकवारं स्मृत्वा आगच्छन्तु तदानीमेव अवगम्यते अन्यथा नैव अवगम्यते भवतु तर्हि एतावत्पर्यन्तं यत् अपरवृत्तित्वं न्यूनदेशवृत्तित्वं न्यूनवृत्तित्वम् इत्यागतं यत् तत् अन्यच्च एतावत्पर्यन्तं यत् जातं तस्य चिन्तनं भवतु तदुत्तरमेव पठामः अग्रे आम् महोदय